స్టార్ట్ చేయి, నీ ఇంట్రడక్షన్ చెప్పు. నా పేరు మనస్వి. నేను 4th క్లాస్లో చదువుతున్నాను. ఈరోజు నేను మాడ్యూల్ 2 చెప్తున్నాను. మీ అమ్మ పేరు, నాన్న పేరు, మీ టీచర్ పేరు కూడా చెప్పు. మా అమ్మ పేరు జగదీశ్వరి, మా నాన్న పేరు మారుతి, మా టీచర్ పేరు మల్లేశ్వరి. ఓకే నాన్న, సరే స్టార్ట్ చేద్దాం. యుధా మన్యుశ్చ విక్రాంతః యథా మన్యుశ్చ విక్రాంతః ఉత్తమౌజాశ్చ వీర్యవాన్ సౌభద్రో ద్రౌపదేయాశ్చ సర్వ ఏవ महारथाः अस्माकं तु विशिष्टाये तान् निबोधद्विजोत्तमा नायका मम सैन्यस्य सम्यर्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तस्तथैव च अन्ये च बहवः शूराः पथर्ते त्यक्तजीविताः नानाशास्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तु जमे तेषां बलं भीमाभिरक्षितम् काश्यश्च परमेश्वासः काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्कान्दद्मुः पृथक् पृथक् सघोषो धार्तराष्ट्राणां हृदयान् व्यधारयत् नभश्च पृथिवीं चैव तुमुलोऽभ्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः पाञ्चजन्यं ऋषिकेशः ఒక్క నిమిషం మళ్ళీ చెప్పు. అథ వ్యవస్థితాన్ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् स्वबान्धवान् धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतान्निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्त्वा ऋषिकेशः एवमुक्तो हृषीकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षितान् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्रापश्यत् स्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा अहो बत महत्पापम् कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं सदनमुद्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्ररणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वा अर्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य शशरं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः.
सर्वयोनिषु कौन्तेय सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्त्याः तासां ब्रह्म महद्योनिः अहं बीजः प्रदः पिता सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्त्याः तासां ब्रह्म महद्योनिः अहं बीजः प्रदः पिता सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययं तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयं सुखसंगेन बध्नाति ज्ञानसंगेन चानघ रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवं तन्निबध्नाति कौन्तेय कर्मसंगेन देहिनं तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तन्निबध्नाति भारत सत्त्वं सुखे सञ्जयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे सञ्जयत्युत रजस्तमश्चाभिभूय सत्त्वं भवति भारत सत्त्वं भवति भारत रजसत्त्वं तमश्चैव तमसत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भः कर्म नाम शमस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च रजस्येतानि जायन्ते विवृद्धे कुरु नन्दन गुणानेतानतीत्यत्रीन् देहि देहसमुद्भवान् जन्म मृत्युजरा दुःखैः विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्गैस्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैतान् त्रीन् गुणानतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टिः सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनः गुणैर्यो न विचार्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यः तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ब्राह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्य कान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां वेदमिमं शृणु आयुस्सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्याः स्निग्धाः स्थिरा हृद्याः आहाराः सात्विकप्रियाः कट्वां ललवना तृष्ण तीक्ष्णरुक्षविदाहिनः आहारा राजसस्येष्टाः दुःखशोकामयप्रदाः ज्ञातयामं गतरसं पूतिपरीक्षितं च यत् उच्छिष्टमपि चामेद्यं भोजनं तामसप्रियम् अफलाकाङ्क्षिभिः
अफलाकाङ्क्षिभिर्यज्ञः विधिवृष्टो य इच्छते यस्तव्यमेवेति मनः समाधाय स सात्विकः अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् इच्छते भरतश्रेष्ठ तयज्ञं विद्धि राजसं विधिहीनमसृष्टानं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विजगुरुप्राज्ञ पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं सैव वाङ्मयं तप उच्यते आदेशकाले यद्दानम् आदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतं दातव्यमिति यद्दानं दीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं राजसंस्मृतं यत्तु प्रत्युपकारार्थं फलमुद्दिश्य మళ్ళీ చెప్పు ఆదేశకాలే యద్దానం आदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतं दातव्यमिति यद्दानं తత్సదితి నిర్దేశः ॐ तत्सदिति निर्देशः ब्राह्मणस्य विदस्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादोमित्युदाहृत्य यज्ञदानतपःक्रियाः ज्ञानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः తస్మాదో మిత్యుదాహృత్య యజ్ఞదాన తపక్రియాः ప్రవర్తంతే విధానోక్తాः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तदित्यनभिसन्धाय फलमुद्दिश्य वा पुनः दीयते యజ్ఞతపక్రియాः फलं यज्ञतपःक्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सत्सप्तः पार्थयुज्यते यज्ञे तपसि दाने च सितस्तदिति चोच्यते कर्म चैव तदर्थीयं तदित्येवाभिधीयते अश्रद्धया हुतं दप्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो इह ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः ఎలా చెప్పావు నువ్వు నీకేమనిపిస్తుంది బాగా చెప్పావా కానీ కొన్ని మిస్టేక్స్ ఉన్నాయి మిస్టేక్స్ ఉన్నాయి ఇప్పుడు మదర్థేకి మదహర్తే అంటున్నావు వ్యధారయత్కి వ్యధారయత్ రెండు చోట్ల ఇవి పెడుతున్నావు మహాప్రాణాలు విసృజ్య సశరం చాపం విసృజ్య అంటున్నావు అది కరెక్షన్ చేసుకో సరేనా విసృజ్య సశరం చాపం తర్వాత 17th చాప్టర్లో 27th దానేచాకి ధానేచా ఇక్కడ కూడా లేని చోట మహాప్రాణం పెట్టావు సో ఇవన్నీ మిస్టేక్స్ లేని చోట్ల మహాప్రాణం పెడుతున్నావు అది ఇంపార్టెంట్ ఉన్న చోట్ల ఎలా అయితే పెట్టకుండా ఉండకూడదో లేని చోట్ల కూడా పెట్టకూడదు సరేనా అల్ప ప్రాణాలు అలాగే పలకాలి ఓకే సో ఒక్క నిమిషం